अमरकोशः नाम लिङ्गानुशासनं प्रथमं काण्डम् अथ शब्दवर्गः ब्राह्मी तु भारती भाषा गीर्वाग्वाणी सरस्वती याहारमुक्तिर्लपितं भाषितं वचनं वचः अपभ्रंशोपशब्दस्य शास्त्रे शब्दस्तु वाचकः सिंसुबन्धचयो वाक्यं क्रियावाकारकान्विता श्रुतिस्त्रीवेदानाम्नाय श्रीधर्मसुदद्भिः स्त्रियां वृक्षां यजुषीति वेदास्त्रयस्त्रैः शिक्षेत्यादिश्रुते रक्तम् ओङ्काराप्रणवो समो इतिहासपुरावृत्तमुदात्याद्याश्रयस्वराः आन्वीक्षिकीदण्डनेतिस्तर्कविद्यार्थशास्त्रयोः आख्यायिकोपलब्धार्था पुराणं पञ्चलक्षणं प्रबन्धकल्पना कथा प्रवाहलिका प्रहेलिका श्रुतिस्तु धर्मसंहिता समाहृतिस्तु सङ्ग्रहः समस्यासु समासाः किं वदन्ति जनश्रुतिः किं सरिया वदतु श्रियां वृक्षामैषीति वेदाश्रयश्री शिक्षेत्यादिश्रुते रक्तमोङ्कारप्रणवो समो इतिहासः पुरावृत्तमिदाद्याद्याश्रयस्वराः पुनः पुनः वदतु तत्र इतिहासः पुरावृत्तम् उदात्याद्याश्रयस्वराः उदात्ताद्याः उदात्ताद्यास्त्रयस्वराः उदात्ताद्याश्रयस्वराः अन्वीक्षिकी दण्डनीतिस्तर्कविद्यार्थशास्त्रयोः आख्यायिकोपलब्धार्थ पुराणं पञ्चलक्षणम् प्रबन्धकल्पना कथा प्रवाहलिका प्रहेलिका स्मृतिस्तु धर्मसंहिता समाहृतिस्तु सङ्ग्रहः समस्यासु समासार्था किं वदन्ति जनश्रुतिः वार्ता प्रवृत्तिर्वृद्धान्ता वदन्तस्या वयः आख्यावे अभिधानं च नामधेयं च नाम च पूतिराकारणाह्वानं सम्भूतिर्बहुभिष्वदा विवादो व्यवहारस्यानुपन्यासस्तु वाङ्मुखम् उपोद्घात उदाहार श्रवणं समतः पुमान् पृच्छा च प्रतिवाहतरे समे मिथ्याभियोगोऽभ्याख्यानमथ मिथ्याभिशंसनम् अभिशापः प्रणादस्तु शब्दस्यानुरागः यतः कीर्ति समज्ञा च तव स्तोत्रं स्तुतिर्नतिः आम्रेडिदं विस्तृतुक्तमुच्चैर्हृष्टं दुघोषणा काकुस्त्रियां विकारो यः लोकभीत्याधिध्वनेः अवर्णाक्षेपणिर्वादपरिवादापवादवत् उपक्रोशो जुगुप्सा च कृच्छाञ्जा च गर्हणे पारुष्यमतिवादः स्याद्भर्त्सनं स्वपगारगीः यस्य निन्दौ बालम्भस्तत्र स्यात् परिभाषणं तत्र त्वाक्षारणाय स्यात् एकनिमिषम् वदतु तत्र त्वाक्षारणाय स्यादाक्रोशो मैथुनं प्रति स्याधा भाषणमालापः प्रलापो नर्थकं वचः अनुलापो मुहुर्भाषा विलापः परिदेवनम् विप्रलापो विरोधोक्तिः संलापो भाषणं मिथः सुप्रलापः सुवचनम् अपलापस्तु निन्नवः चोद्यमाक्षेपाभियोगौ शावाक्रोशौ दुरेषणा पुनः तत्र त्वाक्षारणाय स्यादाक्रोशो मैथुनं प्रति स्यादाभाषणमालापः लापो नच्छकं वचः अनुलापो मुहुर्भाषा विलापः परिदेवनम् विप्रलापो विरोधोक्तिः संलापो भाषणं मिथः सुप्रलापः सुवचनमपलापस्तु निन्नवः चोद्यमाक्षेपाभियोगौ शापाक्रोशौ दुरेषणा अस्तु श्वः मेलिष्यामः वा कथां वदति वा वदतु Once upon a time, when Brahma did a yagam, he forgot to invite his wife Saraswati. Because of that, Saraswati became angry and came to destroy the yagam as a river. As she came very forcefully, the river's name is Vegavati. Brahma prayed Bhagavan to save the yagam. So, Vegasetu Perumal lied down in front of the yagam to save the yagam. Vegasetu Perumal advised Saraswati not to get angry on her husband and told her that a wife should encourage her husband's spiritual activities. And Brahma continued the yagam. As a result, Vardaraja Perumal appeared from the yagam. Since Vardaraja Perumal appeared from fire, he has some scars on his face.
He has what? Some scarce. Oh, okay. Scars. Scarce. Okay. This is about Varadaraja Perumal. Very nice. अस्तु शान्तिमन्त्रं वदति वा? सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः। अस्तु